नमः। ॐ शाङ्कर्यै नमः। ॐ शाम्भव्यै नमः। ॐ शान्तायै नमः। ॐ चन्द्रसूर्याग्निलोचनायै नमः। ॐ सुजायै नमः। ॐ जलभूमिष्ठायै नमः। ॐ जाह्नव्यै नमः। ॐ जलपूजितायै नमः। ॐ शास्त्रायै नमः। ॐ शास्त्रमय्यै नमः। ॐ नित्यायै नमः। ॐ शुभायै नमः। ॐ चन्द्रार्धमस्तकायै नमः। ॐ भारत्यै नमः। ॐ भ्रामर्यै नमः। ॐ कराण्यै नमः। ॐ కృష్ణపింగళాయై నమః. అంటే ఇందాక మీ దగ్గర కదంబ పుష్పాలు ఇచ్చారు కదా, కదంబ పుష్పాలు అవి స్నానాలు చేస్తారు. ఓం కరాణ్యై నమః. ఓం కృష్ణపింగళాయై నమః. ఓం బ్రాహ్మ్యై నమః. ఓం నారాయణ్యై నమః. ఓం రౌద్రే నమః. ఓం చంద్రామృత పరిష్కృతాయై నమః. ఓం జ్యేష్ఠాయై నమః.